हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीश मुखपङ्कजपद्मबन्धो श्रीसादिदेव गणपूजित पादपद्मा वल्लीसनाथ मम देहि करावलम्बम् देवादिदेवनुत देवगणाधिनाथ देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपादा देवर्षिनारद मुनीन्द्रसुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम् नित्यान्नदान निरताखिलरोगहारिन् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागमप्रणव वाच्य निजस्वरूपा वल्लीसनाथ मम देहि करावलम्बम् क्रौञ्चासुरेन्द्र परिखण्डनशक्तिशूला पाशादिशस्त्रपरिमण्डित दिव्यपाणे श्रीकुण्डलीस धृततुण्डशिखीन्द्रवाहा वल्लीसनाथ मम देहि करावलम्बम् देवादिदेव रथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तं सूरं निहच्य सुरकोटिभिरीड्यमाना वल्लीसनाथ मम देहि करावलम्बम् हारादिरत्नमणि युक्तकिरीटहारा केयूरकुण्डल लसत्कवचाभिरामा हे वीरतारक जयाज्मर बृन्दवञ्जा वल्लीसनाथ मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रित गाङ्गतो यैः पञ्चामृतैः प्रमुदितेन्द्रमुखैर्मनीन्द्रैः पट्टाभिषिक्त हरियुक्त परासनाथ वल्लीसनाथ मम देहि करावलम्बम् श्रीकार्तिकेय करुणामृत पूर्णदृष्ट्या कामादिरोगकलुषीकृत दुष्टचित्तं भक्त्या तु माम कलाधरकान्तिकाच्या वल्लीसनाथ मम देहि करावलम्बम् सुब्रह्मण्यकरावलम्बं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्यकरावलम्बमिदं प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति. ఈ సుబ్రహ్మణ్య కరావలంబ స్తోత్రం చదవమని తమ్ముడు సుధాకర్ అడిగాడు, అందుకని చదివాను. బంధువులందరూ ఆదరించి ఆశీర్వదిస్తారని ఆశిస్తూ మీ కూచి మల్లికా శర్మ.